नमस्ते। व्यासाय भवनाशाय श्रीशाय गुणराशये हृद्याय शुद्धविद्याय मध्वाय च नमो नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। आदौ आभासीयपटले उपस्थितेभ्यः श्रोतृभ्यः विद्वत्तल्लजेभ्यश्च नमस्कारपूर्वक स्वागतं ब्रवीमि। ततः अभिनवव्यास ज्ञानसरस्वती ब्रह्मश्रीः कंदाडै रामानुजाचार्य स्मृतिव्याख्यानमाला परम्परायाम् अद्य 11तमं व्याख्यानं ब्रह्मपुराणमधिकृत्य विद्यते। अस्य पुराणस्य व्याख्याता अस्ति आचार्यः शिवराम भट्ट महोदयः। एते महोदयाः तिरुपतिस्थ राष्ट्रीय संस्कृत विश्वविद्यालये रिसर्च एंड पब्लिकेशन विभागाध्यक्षाः सन्ति। अपि च एते विद्वांसः व्याकरणे पुनः एजुकेशन मध्येपि PhD द्वयं प्राप्तवन्तः। तेभ्यः महोदयेभ्यः संस्कृतपरिषत् पक्षतः मत्पक्षतश्च नमस्कारपूर्वक स्वागतं करोमि। स्वागतं महोदय। अपि च अस्याः सभायाः अध्यक्षाः आचार्य पेन्ना मधुसूदन महोदयाः, तेभ्यः अपि अहं स्वागतीकरोमि। ते मध्ये मार्गे सन्ति, ते मध्ये प्रविशन्ति। एवं आचार्य शिवराम भट्ट महोदयस्य मुखारविन्दात् ब्रह्मपुराणं श्रोतुं वयं सर्वे उत्सुकाः स्मः। कृपया भवतां व्याख्यानवचोभिः अस्मान् पवित्रीकुर्वन्तु इति अहं सविनयं प्रार्थये। आम्, को-होस्ट् कृतवान् महोदय, एकवारम्। एवं दृश्यते खलु? आम्, दृश्यते महोदय, दृश्यते। एवं सर्वेभ्यो नमः। विद्वन्नदीव्रातसहस्रपूर्णं तथा सहस्रप्रभुरत्नपूर्णं वेदादिवाक्यार्थतरङ्गलोलं सभासमुद्रं प्रणमामि मूर्धना। नमस्सभायै साध्यक्षायै। पुराणपरिचयः इति मुख्यं विषयम् उपलक्ष्य आयोज्यमानायाम् अस्यां व्याख्यानमालायाम् अद्य मम कृते कश्चन विषयः पुराणान्तर्गतः ब्रह्मपुराणपरिचयः इति विषयः प्रदत्तः। यथामति इमं महान्तं विषयम् अधिकृत्य अल्पे समये स्थूलपरिचयं प्रदातुम् अभिलषामि। तत्प्रथमं किञ्चित् भवतां पुरस्तात् उपस्थापयितुं कश्चन अवसरः मह्यं प्रदत्तः। संस्कृतपरिषदः निदेशकैः आचार्यैः पेन्ना मधुसूदनवर्यैः तेभ्यः प्रणामाः। एवमेव अस्मिन् आपटले ये संस्कृतानुरागिणः विद्वांसः समुपस्थिताः तेभ्यः सर्वेभ्यः अपि मम प्रणामाः।
अयं ब्रह्मपुराणम् इति विषयः महान् वर्तते। यतोहि सहस्राधिकाः श्लोकाः प्रत्येकं पुराणे यथा भवन्ति तथैव ब्रह्मपुराणेऽपि दशसहस्राधिकाः श्लोकाः सन्ति। अतः निर्दिष्टे समये स्थूलपरिचयः एव वक्तुं शक्यः। ब्रत्रयपुराणेषु इदम् आद्यं पुराणं ब्रह्मपुराणं। तत्र मङ्गलश्लोकादारभ्य पुराणप्रशंसापर्यन्तं सहस्राधिकाः विषयाः तत्र प्रोक्ताः सन्ति। इदानीं ब्राह्मपुराणं इति ब्राह्मपुराणविषये तत्र पीठिकायां प्रतिपादितमस्ति। ब्राह्मं पुराणं तत्रादौ सर्वलोकहिताय वै व्यासेन वेदविदुषा समाख्यातं महात्मना तद्वै सर्वपुराणानां धर्मकामार्थमोक्षदं नानाख्यानेतिहासाढ्यं दशसाहस्रमुच्यते इति तत्र पीठिकायां ब्रह्मपुराणस्य लघुपरिचयः प्रदत्तः। महात्मना वेदविदुषा व्यासेन सर्वलोकहिताय इदं ब्रह्मपुराणं सर्वपुराणेषु अन्यतमं धर्मकामार्थमोक्षदं नाना आख्यान इतिहासेन गभीरं दशसहस्राधिकश्लोकयुक्तं पुराणम् उच्यते इति। तत्र आहत्य 45,200 अध्यायाः एवं 13,000 श्लोकाः वर्तन्ते इति तत्र उल्लेखः दृश्यते। अयं स्थूलः परिचयः। ततः प्रथमाध्याये आदौ मङ्गलाचरणं क्रियते। यस्मात् सर्वमिदं प्रपञ्चरचितं मायाजगज्जायते यस्मिंस्तिष्ठति याति चान्तसमये कल्पानुकल्पे पुनः यं ध्यात्वा मुनयः प्रपञ्चरहितं विन्दन्ति मोक्षं ध्रुवं तं वन्दे पुरुषोत्तमाख्यममलं नित्यं विभुं निश्चलम् इति। तत्र पुरुषोत्तमाख्यं निर्मलं नित्यं व्यापकं निश्चलं परमात्मानं वन्दे। यस्मात् सर्वमिदं प्रपञ्चरचितं मायाजगत् उत्पद्यते यस्मिन् अन्तसमये कल्पानुकल्पे पुनः तिष्ठति पुनः याति तादृशं पुरुषोत्तमाख्यं मुनयः ध्यात्वा प्रपञ्चरहितं ध्रुवं मोक्षं प्राप्नुवन्ति। तादृशं भगवन्तं पुरुषोत्तमं वन्दे इति तत्र व्यासः मङ्गलाचरणे कथयति। ततः सृष्टेः आरम्भः भवति। यथा एकदा नैमिषारण्ये ऋषयः शौनकादयः पप्रच्छुर्मुनयं मुनयः सर्वे सूतं पौराणिकं खलु इति तत्र पुराणेषु यथा परम्परा प्रसिद्धा वर्तते तद्वत् प्रथमं तावत् तत्र नैमिषारण्यवर्णनं क्रियते। सुपुण्ये नैमिषारण्ये पवित्रे सुमनोहरे नानामुनिजनाकीर्णे नानापुष्पोपशोभिते यजतां नैमिषेयाणां सत्रे 12 वार्षिके आजग्मुस्तत्र मुनयः तथान्ये विद्विजातयः
तानागतान् विदांस्ते तु पूजां चक्रुर्यथोचितां तेषु तत्रोपविष्टेषु ऋत्विग्भिः सहितेषु च। एवं रूपेण तत्र नैमिषारण्यस्य वर्णनं क्रियते। नैमिषारण्ये सूतः पौराणिकः मतिमान् आजगाम। तत्राजगाम सूतस्तु मतिमाल्लोमहर्षणः तं दृष्ट्वा ते मुनिवराः पूजां चक्रुर्मुदान्विताः सोऽपि तान् प्रतिपूज्यैव संविवेशवरासने कथां चक्रुस्तदान्योन्यं सूतेन सहिता द्विजाः। एवं नैमिषारण्ये प्राप्तं सूतं पौराणिकं तत्रत्याः मुनयः पूजां चक्रुः। एवं सूतः अपि मुनीन् प्रणतवान् इति तत्र वर्ण्यते। अनन्तरं तत्र मुनयः सूतं पृष्टवन्तः लोमहर्षणाख्यं तत्र सृष्टिविषये कथयितुं सः लोमहर्षणः क्रमेण तत्र सृष्टिविषये कथयति। प्रथमम् अपां सृष्टिविषये, ततः ब्रह्मणः उत्पत्तिविषये, ततः मरीच्यादि ऋषीणाम् उत्पत्तिविषये। एवं तत्र प्रथमाध्याये आहत्य पञ्चसप्ततिः श्लोकाः उक्ताः। आदिसर्गवर्णनम् इति प्रथमाध्यायस्य नाम भवति। तत्र अनेके विषयाः प्रोक्ताः, यथा ब्रह्मणः अपाम् उत्पत्तिः इति प्रथमं, यतोहि जले एव प्रलयो भवति, जलादेव उत्पत्तिः इति कारणेन प्रथमम् अपां सृष्टिः तत्र उक्ता, अनन्तरं ब्रह्मणः सृष्टिः उक्ता। पुनः ब्रह्मणः अण्डद्वैधीकरणमुक्तं, ब्रह्मणः एव मरीच्यादि ऋषीणाम् उत्पत्तिः, रुद्रादीनाम् उत्पत्तिः, पुनः वैवस्वतमनोः उत्पत्तिः। एवं तत्र आदिसर्गस्य श्रवणफलमपि उक्तम्। अनन्तरं सृष्टिकथनारम्भः कृतः द्वितीयाध्याये। विशिष्य तत्र स्वायम्भुव मनुवंशकथनं, दक्षकन्यासन्ततिवर्णनं, षष्टिकन्यानां विवाहवर्णनं, एवं तत्र प्रचेतसाम् उत्पत्तिः, ऋतुजन्म, दक्षसमुद्भवः, एवं नैके विषयाः तत्र प्रतिपादिताः। एवं तत्र भूतसर्गश्रवणफलमपि अध्यायस्य अन्ते उक्तम्। अस्मिन् अध्याये नाम सृष्टिकथनाख्ये द्वितीये अध्याये आहत्य 57 श्लोकाः सृष्टिकथनयुक्ताः वर्णिताः। एवं अस्यामेव शृङ्खलायाम् अग्रे देवासुरोत्पत्तिः वर्णिता। तत्सन्ततिवर्णने मरुदुत्पत्तिः, वायोः उत्पत्तिः वर्णिता। भूतसर्गश्रवणफलं तत्र अग्रे अन्ते कथितम्। एवम् अस्य अध्यायस्य नाम भवति देवासुरोत्पत्तिवर्णनम् इति। अस्मिन् अध्याये आहत्य 66 श्लोकाः उक्ताः वर्तन्ते। पुनः अग्रिमः चतुर्थः अध्यायो भवति पृथोः जन्ममाहात्म्यकथनम् इति। अयं मुख्यः विषयः, परन्तु अस्मिन् अध्याये अन्येपि बहवः विषयाः आगताः। यथा तत्र वेणराजस्य चरित्रवर्णनं कृतं, पुनः तस्य दुश्चरितावलोकनात् ऋषिकृतं शापदानमपि वर्णितम्।
पुनः ऋषिशापात् मृतस्थवेणस्य बाहुमन्थनात् पृथोः जन्म वर्णितं, पृथोः राज्याभिषेकः वर्णितः, पृथुराज्यस्थितिवर्णनं कृतं, पुनः बन्दिमागधकृता पृथुस्तुतिः वर्णिता, पृथुकृतं पृथिवीशासनं वर्णितं, पृथुना वसुधायाः दोहनं यत् कृतं तद्वर्णितं, पुनः अन्यैः देवादिभिः पृथिव्याः यद् दोहनं कृतं तस्मिन् विषयेपि वर्णनं कृतं। दोहने वत्सपात्र क्षीरदोग्ध्रो वर्णनं कृतम्। एवं मुख्यतया पृथुसम्बद्धाः विषयाः विचाराः अस्मिन् अध्याये प्रस्तुताः। आहत्य 22,100 श्लोकाः अस्मिन् अध्याये वर्णिताः वर्तन्ते। एवं पञ्चमे अध्याये तत्र मन्वन्तरकथारम्भः भवति। अस्मिन् अध्याये देवर्षीणाम् इन्द्रादीनां निरूपणं कृतं। पुनः प्रलयादिविचारः अत्र कृतः अस्ति। महाप्रलय अल्पप्रलयादि कथनम् अत्र कृतं वर्तते। एवम् आहत्य अस्मिन् अध्याये 64 श्लोकाः मन्वन्तरकीर्तनार्थं तत्र वर्णिताः वर्तन्ते। अग्रिमाध्याये सप्तमे अध्याये सूर्यवंशकथनस्य आरम्भः क्रियते। अस्मिन् अध्याये आदित्यपुत्रकन्यानिरूपणं, छायासंज्ञयोः संवादः, छायासंज्ञयोः चरित्रवर्णनं, पुनः विवस्वतादि मनुसंवादः, छायायाः वडवारूपधारणम् इति इत्यादयः विषयाः अस्मिन् अध्याये कृताः। अस्य अध्यायस्य नाम भवति आदित्योत्पत्तिकथनमिति। अस्मिन् आहत्य 54 श्लोकाः वर्तन्ते। एवमेव अग्रिमाध्यायेपि सूर्यवंशस्य वर्णनं कृतं, यत्र 9,100 109 श्लोकाः सूर्यवंशस्य वर्णनार्थमेव अग्रे कथिताः सन्ति। तत्र मन्वादीनां वर्णनं, इक्ष्वाकुवंशस्य वर्णनं, विशिष्य रघुवंशे येषां राज्ञां वयं कथां शृणुमः, केषाञ्चन राज्ञां तत्र वर्णनम् अपि तत्र वर्तते अस्मिन्नेव अध्याये। पुनः अष्टमे अध्याये सूर्यवंशवर्णनमेव अग्रे अनुस्रियते। तत्र राज्ञः हरिश्चन्द्रस्य वर्णनम्, एवं सगराणाम् उत्पत्तिः, तेषां नाशः, पुनः सागरोद्धारार्थं भगीरथस्य उत्पत्तिः, पुनः भगीरथप्रयासः, एते सर्वे विषयाः सूर्यवंश कथनाध्याये एव उक्ताः सन्ति। अस्मिन् अध्याये 95 श्लोकाः तत्र वर्णिताः वर्तन्ते। एवं अग्रे सोमोत्पत्तिः इति दशमे अध्याये मुख्यः विषयः आरभ्यते। दशमादध्यायात् तत्र सोमोत्पत्तिवर्णनम् इति मुख्यः विषयः। अस्मिन् अध्याये प्रथमं तावत् अत्रिनेत्रप्रसवात् वारि दशधा जातम् इति वर्णनं क्रियते। अनन्तरं ब्रह्मणः आज्ञया दशदिक्कृतं तेजोधारणम् इति विषयः वर्ण्यते। पुनः ब्रह्म पुत्रकृता सोमस्तुतिः आरभ्यते। चन्द्रस्य बीजौषध्यादि आधिपत्यप्राप्तिकथनं वर्ण्यते। पुनः तत्र राजसूययागस्यापि वर्णनं क्रियते, येन तत्र सोमोत्पत्तेः सम्बन्धः स्यात्। एवं नैके विषयाः अस्मिन् अध्याये वर्णिताः सन्ति।
पुनः सोमवंशवर्णनम् अग्रिम अध्याये क्रियते, 11 अध्याये। तत्र वृद्धक्षत्रप्रसूतिनिरूपणं क्रियते मुख्यतया। आहत्य 61 श्लोकाः तत्र वर्णिताः वर्तन्ते। एवमेव अस्मिन्नेव मुख्यविषये अन्येषां तत्र महर्षीणामपि राज्ञामपि वर्णनं क्रियते। यथा तत्र विश्वामित्रमहर्षेः उत्पत्तिः, तस्य तपस्यादिकं, पुनः परशुरामस्य, जमदग्नेः इत्यादीनां महर्षीणां तत्र वर्णनं क्रियते। पुनः तस्मिन्नेव क्रमे आयोः अपि पञ्चपुत्रोत्पत्तिवर्णनं क्रियते। आयुपुत्रस्य रजेः वर्णनं क्रियते। पुनः दैत्यानां जयार्थं देवानां स्तुतिः रजि रजेः द्वारा या प्रार्थना कृता तस्याः वर्णनमपि तत्रैव क्रियते। एवं तत्र बहवः विषयाः सोमोत्पत्तिः इति मुख्यविषये 4 अध्यायेषु विशिष्य वर्णिताः। अस्मिन् अध्याये आहत्य 51 श्लोकाः वर्तन्ते। पुनः विशिष्य रजेः चरित्रवर्णनमपि मुख्यतया कृतं वर्तते, तस्य माहात्म्यम् अधिकृत्य। अनन्तरं मुख्यः विषयः भवति 13 अध्याये। वस्तुतः 200 अध्यायाः सन्ति, अतः एकैकस्य अध्यायस्य तात्पर्यमपि वदामश्चेदपि महान् समयो भवति, समयः अपेक्षते। अतः सारल्येन साकल्येन केचन अंशाः एव तत्र प्रतिपाद्यन्ते, परिचयात्मकाः विषयाः। एवं पूर्ववंशवर्णनमिति अग्रे आरभ्यते 13 अध्याये। तत्र राज्ञः दुष्यन्तस्य उत्पत्तिः, कार्यम्, एवं भरतोत्पत्तिः, पुनः अग्रे भरतप्रभृतीनां पुरुषाणां भारतानां तत्र वर्णनं क्रियते। अनन्तरं पुरोः राज्ञः वर्णनं क्रियते। एवं सोमवंशप्रसिद्धानां शान्तनुप्रभृतीनां जयमेजयान्तानां राज्ञां कथनम् अस्मिन् 13 अध्याये क्रियते। पुनः कार्तवीर्यं प्रति मनोः मुनेः यः शापः वर्तते तस्य वर्णनमपि अस्मिन्नेव अध्याये कृतं वर्तते। पुनः 14 अध्याये यदुपुत्रस्य क्रोष्टोः वंशवर्णनं क्रियते। तत्र भगवतः श्रीकृष्णस्यापि जन्मवर्णनं तत्र क्रियते अस्मिन्नेव अध्याये। तत्र आहत्य 69 श्लोकाः वर्तन्ते। एवमेव प्रसिद्धः यः यदुवंशस्य वंशः भवति वृष्णिवंशः इति, तद्वंशस्यापि वर्णनम् अग्रे क्रियते। तत्र आहत्य 62 श्लोकाः भवन्ति। अग्रे सत्रादिदुपाख्यानवर्णनं क्रियते। अवान्तरविषयाः अपि मध्ये मध्ये आयान्ति। अस्मिन् 16 अध्याये स्यमन्तकप्रत्यानयननिरूपणमपि अस्मिन्नेव अध्याये कृतं वर्तते। अत्रापि 69 श्लोकाः वर्तन्ते। पुनः स्यमन्तकोपाख्यानवर्णनं मुख्यतया अग्रिमे अध्याये 7 अध्याये क्रियते। यः प्रसिद्धः विषयः अस्माकं व्यवहारे वर्तते, सः तस्य विषयाः मुख्यतया अस्मिन् अध्याये निरूपिताः। अत्र 40 श्लोकाः वर्तन्ते। पुनः
भुवनकोशद्वीपवर्णनम् अष्टादशे अध्याये क्रियते। तत्र आहत्य 62 श्लोकाः भवन्ति। पुनश्च जम्बूद्वीपवर्णनम् 19 अध्याये क्रियते। ब्रह्मपुराणस्य 19 अध्याये वयं संकल्पे वदामः जम्बूद्वीपे भरतखण्डे इति। जम्बूद्वीपं नाम किम्, कुत्र भवति इत्युक्ते तत्र ब्रह्मपुराणे एवं वर्णितम्। उत्तरेण समुद्रस्य हिमाद्रेश्चैव दक्षिणे वर्षं तद्भारतं नाम भारती यत्र सन्ततिः। एवं रूपेण तत्र भारतस्य एकः भौगोलिकपरिचयः तत्र उच्यते। नवयोजनसाहस्रो विस्तारश्च द्विजोत्तमाः कर्मभूमिरियं स्वर्गमपवर्गं च पृच्छताम् इति। तत्र इयं कर्मभूमिः, भरतभूः कर्मभूमिः। नवयोजनसाहस्रं विस्तारः अस्य भरतभूमेः वर्तते। महेन्द्रो मलयसह्यः शुक्तिमान् वृक्षपर्वतः विन्ध्यश्च पारियात्रश्च सप्तात्र कुलपर्वताः इति अस्मिन् भरतखण्डे एते सप्त कुलपर्वताः वर्तन्ते मुख्यतया। पुनः गंगा सरस्वती शुतुद्रिः इत्यादयः नद्यः अपि वर्तन्ते इति नदीनामपि वर्णनम् अत्र क्रियते। इतः स्वर्गश्च मोक्षश्च मध्यञ्चान्ते च गच्छति इति जम्बूद्वीपस्य माहात्म्यमपि अस्मिन् अध्याये कृतं वर्तते। सम्पूर्ण भरतखण्डस्य परिचयः अत्र पर्वतानां नामभिः नदीनां नामभिः विशिष्य कृतो वर्तते। जम्बूद्वीपस्य परिचयः अस्मिन् अध्याये। अग्रे अवान्तरविषयाः अपि अत्र आगताः। समुद्रद्वीपपरिमाणवर्णनमपि एतद्विषयान्तर्गतत्वेन अग्रिमे अध्याये कृतः। तत्र 99 श्लोकाः समुद्रद्वीपपरिमाणवर्णनविषये एव वर्तन्ते। एवमेव अग्रे पातालप्रमाणवर्णनमपि अग्रिमे अध्याये क्रियते। तो हि वयं अतल वितल सुतल तलातल रसातल आदि लोकान् शृणुमः। 14 भुवनानि इति वयं शृणुमः। तत्र पाताललोकस्यापि वर्णनं क्रियते 11 अध्याये। 10,000 पातालं मुनिसत्तमाः अतलं वितलं चैव नितलं सुतलं तथा तलातलं रसातलं पातालं चापि सप्तमम्। कृष्णा शुक्लारुणा पीता शर्करा शैलकाञ्चनी भूमयो यत्र विप्रेन्द्र वरप्रासादशोभिताः तेषु दानवदैतेय जातयः शतशः स्थिताः। एवं रूपेण तत्र यत्र इत्युक्ते यत्र पाताले कृष्णा शुक्लादयः भूमयः वरप्रसादशोभिताः भवन्ति। पुनः तत्र दानवदैतेयजातयः शतशः स्थिताः। तादृशः वर्तते पाताललोकः इति 27 श्लोकैः अस्य लोकस्य वर्णनं कृतं। पुनः अग्रिमेपि तत्र अधोऽधो गच्छति इति वयं वदामः। येन पापं क्रियते सः पातालं गच्छति। अतः तत्र नरकमपि तत्र भवति इति पातालनरककीर्तनमिति अग्रे 22 अध्याये 50 श्लोकैः वर्णनं क्रियते। नरकस्य नरकसम्बद्धं वर्णनं पाताललोकसम्बद्धतया एव क्रियते। पुनश्च भूः भुवः सुवः इति अस्माभिः लोकः उच्यते।
भूः इति भूलोकः, भुवः इति अन्तरिक्षलोकः, स्वः इति स्वर्गलोकः। एवं रूपेण अस्माभिः भूर्भुवस्वः इति उच्यते। तद्विषयेपि त्रयोविंशे अध्याये बहवः श्लोकाः इत्युक्ते 44 श्लोकाः उक्ताः सन्ति। तर्हि भूलोकः कः भवति इति चेत् पादगम्यं तु यत्किञ्चित् वस्त्वस्ति पृथिवीमयं स भूर्लोकः समाख्यातः विस्तारोऽस्य मयोदितः इति। पादगम्यं तु यत्किञ्चित् इत्युक्ते अस्माभिः पद्भ्यां यस्मिन् लोके चल्यते गम्यते यत्किमपि पृथिवीमयं वस्तु वर्तते तादृशः विस्तृतः लोकः भवति भूलोकः इति। अतः भूः इति उच्यते। भुवः लोकः कः इति चेत् भूमिसूर्यान्तरं यत्तु सिद्धादिमुनिसेवितं भुवर्लोकस्तु सोऽप्युक्तो द्वितीयो मुनिसत्तमाः इति भुवः भुवर्लोकविषये उच्यते। भुवर्लोकः कः इत्युक्ते भूमिसूर्ययोः मध्ये सिद्धादिमुनिसेवितम् इत्युक्ते सिद्धपुरुषाः गन्धर्वयक्षादयः यत्र चरन् भ्रमन्ति चलन्ति तादृशः अन्तरिक्षलोकः भवति भुवर्लोकः इति। पुनः स्वर्लोकः कः इति चेत् ध्रुवसूर्यान्तरं यत्तु नियुतानि 14 स्वर्लोकस्सोऽपि कथितः लोकसंस्थानचिन्तकैः इति। ध्रुवसूर्यान्तरं ध्रुवसूर्ययोः मध्ये इत्युक्ते स्वर्गलोकः इति वयं वदामः। तादृशलोकः भवति स्वर्गलोकः इति। बहुभिः श्लोकैः एतेषां त्रयाणां लोकानां वर्णनं तत्र कृतं। परिचयात्मकः श्लोकः एव अत्र स्वीकृतः। अत्र आहत्य 44 श्लोकाः एतेषां लोकानां वर्णने वर्तन्ते। पुनश्च तत्र ध्रुवसूर्यान्तरम् इति आगतं। तर्हि ध्रुवसंस्थितिविषयेपि अग्रिमे अध्याये 24 षड्विंशत्या श्लोकैः ध्रुवस्थितिवर्णनं क्रियते। अग्रे मुख्यः विषयः भवति तत्र तीर्थवर्णनं। तीर्थक्षेत्राणि भारते बहूनि सन्ति इति वयं जानीमः। तत्र सर्वतीर्थमाहात्म्यवर्णनम् अग्रिमेषु अध्यायेषु क्रियते। विशिष्य 25 तीर्थानां वर्णनम् आरभ्यते। तत्र प्रथमं पुष्करं तीर्थं नैमिषारण्यमेव च प्रयागं च प्रवक्ष्यामि धर्मारण्यं द्विजोत्तमाः धेनुकं चम्पकारण्यं सैन्धवारण्यमेव च पुण्यं च मगधारण्यं दण्डकारण्यमेव च गयाप्रभासं श्रीतीर्थं दिव्यं कनखलं तथा इति। एवं रूपेण तत्र प्रथमं पुष्करं तीर्थं पुष्करतीर्थम् इति प्रथमम् इति आरभ्य नैकेषां तीर्थानां वर्णनं तत्र क्रियते। आपस्तम्भतीर्थवर्णनं क्रियते, यमतीर्थवर्णनं क्रियते, पुनः शुक्लतीर्थवर्णनं क्रियते, चक्रतीर्थवर्णनं क्रियते, विष्णुतीर्थवर्णनं, लक्ष्मीतीर्थवर्णनं, मार्कण्डेयतीर्थवर्णनं, कालञ्जरतीर्थवर्णनं, भानुतीर्थवर्णनं, खड्गतीर्थवर्णनं, आत्रेयतीर्थवर्णनं, देवस्थानाख्यतीर्थवर्णनं, सिद्धतीर्थवर्णनं, नारसिंहतीर्थवर्णनं, किष्किन्धातीर्थवर्णनं, व्यासतीर्थम् एवं पतत्रितीर्थवर्णनं, चक्षुतीर्थवर्णनं, उर्वशीतीर्थवर्णनं, सामुद्रतीर्थवर्णनं, सोमतीर्थवर्णनम् एवं बहुविधानां तीर्थानां वर्णनं तेषां माहात्म्यं प्रामुख्यं च अत्र अग्रिमेषु अध्यायेषु कृतं वर्तते। परिचयात्मकः भागः अस्मिन् अध्याये
षडशीत्या श्लोकैः वर्णितः अस्ति। एवम् अग्रे स्वयंभू ब्रह्मर्षि संवादः षड्विंशे आरब्धः। तत्र आहत्य सप्तत्रिंशता श्लोकैः अयं संवादः वर्णितो वर्तते। पुनश्च अग्रे इत्युक्ते सप्तविंशे अध्याये अस्मिन् पुराणे मुख्यतया भारतदेशस्य वर्णनं तत्र आरभ्यते। भारतदेशस्य भौगोलिकम्, आध्यात्मिकं, चारित्रिकं, सांस्कृतिकं स्वरूपं किं वर्तते इति विषयम् अवगत्य अत्र भारतदेशस्य वर्णनं क्रियते। सप्तविंशे अध्याये पृथिव्यां भारतं वर्षं कर्मभूमिरुदाहृता कर्मणः फलभूमिश्च स्वर्गञ्च नरकं तथा। महेन्द्रो इति पूर्वमेव वर्णितमस्ति। तैः पीयन्ते सरिच्छ्रेष्ठाः ता बुद्ध्यध्वं द्विजोत्तमाः। तैः पीयन्ते इत्युक्ते तत्र अग्रे गंगा सरस्वती सिन्धुः चंद्रभागा तथा परा यमुना शतदुर्विपाशा वितस्तैरावती उहुः। एवं बह्व्यः नद्यः अस्मिन् देशे भवन्ति, बहवः पर्वताः अस्मिन् देशे भवन्ति इति तत्र इयं नाम सम्पूर्णभूखण्डे भारतदेशः यः भवति, भारतवर्षं यद्भवति, सा कर्मभूमिः इति उदाहृता। इयं कर्मभूमिः इति। अन्येषां विषये भोगभूमिः इति अस्माभिः श्रूयते। अग्रेपि तत्र अष्टाविंशे अध्याये कोणादित्यमाहात्म्यवर्णनं क्रियते। यथा कोणार्कसूर्यमन्दिरम् इति वयं शृणुमः, उत्कलप्रदेशे भवति। आस्ते तत्र स्वयं देवः सहस्रांशुर्दिवाकरः कोणादित्य इति ख्यातो भुक्तिमुक्तिफलप्रदः इति कोणार्कसूर्यविषये अस्मिन् अध्याये आहत्य अशीत्या श्लोकैः कोणार्कविषये वर्णनं क्रियते। यः स्वयं सहस्रांशुः सूर्यः देवः निवसति सः कोणादित्यः, कोणार्कः इति भुक्तिमुक्तिफलप्रदः विख्यातः, प्रसिद्धः इति तत्र उच्यते। अनन्तरम् अग्रिमेषु अपि सूर्य वंशस्य विषये, पुनः सूर्य नाम्नां विषये अग्रे वर्णनं क्रियते। सूर्यपूजादिविषये अपि वर्णनं क्रियते। अस्मिन् नवविंशे अध्याये विशिष्य सूर्यपूजा कथं करणीया इति बहुभिः श्लोकैः इत्युक्ते आहत्य एकषष्ट्या श्लोकैः तत्र सूर्यपूजा विहिता। एवं सूर्यस्य माहात्म्यमपि अग्रिमे त्रिंशे अध्याये वर्णितमस्ति। अनादिनिधनो ह्येष पुरुषः शाश्वतो व्ययः तापयत्येष त्रीन् लोकान् भवन् रश्मिभिरुल्बणः इति अयं सूर्यदेवः शाश्वतः, अनिधनः, अनादिनिधनः, नाशरहितः, उल्बणः, रश्मिभिः उल्बणः भवन् त्रीन् लोकान् तापयति इत्युक्ते एतान् भूर्भुवः सुवः इति त्रीन् लोकान् अपि तापयति इति आदित्यमाहात्म्यवर्णनम् अस्मिन् त्रिंशे अध्याये 92 श्लोकैः वर्णितमस्ति। अग्रेपि इत्युक्ते 31 अध्यायेपि आदित्यवर्णनं कृतं। तत्र मार्तण्डपदेन अस्मिन् अध्याये सूर्यस्य वर्णनं कृतमस्ति 39 श्लोकैः। अग्रेपि इत्युक्ते
द्वात्रिंशे त्रयस्त्रिंशे अध्यायेपि सुमार्तण्डजन्मनः इत्युक्ते मार्तण्डसूर्यः मार्ताण्डः ईश्वरः इति उच्यते। इत्युक्ते मृताण्डात् निष्पन्नः मार्तण्डसूर्यः इति सम्प्रदायप्रथा वर्तते। अतः तादृशस्य मार्तण्डसूर्यस्य अस्मिन् अध्याये वर्णनं कृतं। पुनः त्रयस्त्रिंशेऽपि अध्याये सूर्यविषये अष्टोत्तरशतनामान्यपि उक्तानि वर्तन्ते। तत्र आहत्य 49 श्लोकैः सूर्यविषये अष्टोत्तरशतनामानि उक्तानि वर्तन्ते। एवम् अग्रे रुद्राख्यानवर्णनं क्रियते 34 अध्याये। योऽसौ सर्वगतो देवः त्रिपुरारिस्त्रिलोचनः उमाप्रियकरो रुद्रः चन्द्रार्धकृतशेखरः इति भगवतः शिवस्य वर्णनं तत्र आरभ्यते। अग्रे 34 अध्याये तत्र रुद्रपराक्रमः पुनः रुद्रविवाहः एवं बहवः विषयाः तत्र वर्णिताः। रुद्राख्यानवर्णने 1,100 श्लोकाः तत्र उक्ताः वर्तन्ते अस्मिन् अध्याये। पुनः विशिष्य पार्वतीविषयकवर्णनम् अग्रिम अध्याये कृतं वर्तते। 35 अध्याये पार्वत्युपाख्यानम् इति तस्य नाम भवति। तत्र कश्यपहिमवतोः संवादः, तपस्यन्तं हिमवन्तं प्रति ब्रह्मवरप्रदानं, तपोनुरोधेन पुनः नामकरणं, तपस्यन्तीं पार्वतीं प्रति ब्रह्मवरदानम्, एवं पुनः शिवपार्वती संवादः, एवं बहवः विषयाः तत्र वर्णिताः सन्ति पार्वत्युपाख्यानम्। एवम् अग्रेपि 36 अध्याये विवाहविषये शिवपार्वत्योः विवाहविषये विशिष्य स्वयंवरवर्णनं तत्र कृतं। तत्र दक्षसम्बद्धाः विषयाः अपि आगताः वर्तन्ते। पुनः दक्षेण शिवस्य या स्तुतिः कृता सापि तत्र वर्णिता वर्तते 37 अध्याये। नमः पवनवेगाय विरूपायाजिताय च नमः क्लेशविनाशाय दात्रे च शुभसम्पदां नमः पर्वतलिंगाय पर्वतेशाय वै नमः नमः पवनरूपाय शतरूपाय वै नमः नमो भैरवरूपाय विरूपनयनाय च। एवं रूपेण तत्र शिवस्तुतिः अग्रे वर्णिता वर्तते। केवलं श्लोकद्वयमेव उदाहरणत्वेन मया स्वीकृतम्। एवं विशिष्य अत्र शिवस्तुतिः या कृता दक्षेण सा अत्र 30 श्लोकैः वर्णिता। एवमेव पुनः मदनदहनवर्णनमिति मुख्ये विषये हिमवत्परित्यागपर्यन्तम् उमामहेश्वरयोः 38 सर्गे 40 श्लोकैः अग्रे वर्णनं कृतम्। पुनः दक्षयज्ञस्य नाशः यः भगवता शङ्करेण कृतः सः अपि अत्र वर्ण्यते। तथास्त्वित्याह भगवान् भगनेत्रहरो हरः धर्माध्यक्षं महादेवं त्र्यम्बकं च प्रजापतिः जानुभ्यामवनीं गत्वा दक्षो लब्ध्वा भवाद्वरं नाम्नां चाष्टसहस्रेण स्तुतवान् वृषभध्वजम् इति तत्र दक्षयज्ञविध्वंसः
पुनः दक्षेण कृता शिवस्तुतिः तत्र वर्णिता वर्तते। आहत्य 97 श्लोकैः अयं विषयः तत्र वर्णितो भवति। एवमेव पुनः दक्ष दक्षेण स्वयं रचिता उक्ता या शिवस्तुतिः तस्याः पुनः वर्णनं क्रियते दक्षयज्ञध्वंसानन्तरं। नमस्ते देवदेवेश नमस्तेऽन्धकसूदन देवेन्द्रत्वं बलश्रेष्ठ देवदानवपूजित सहस्राक्ष विरूपाक्ष त्र्यक्षयज्ञाधिपप्रिय सर्वतः पाणिपादस्त्वं सर्वतोक्षिशिरोमुखः। एवं रूपेण तत्र दक्षकृतशिवस्तुतिः वर्णिता वर्तते। अस्मिन् अध्याये 4 आहत्य 37 श्लोकाः भवन्ति। अग्रे एकाम्रक्षेत्रमाहात्म्यवर्णनं क्रियते एकस्मिन् अध्याये एकचत्वारिंशे अध्याये। इत्युक्ते मुख्यतया अयं विषयः तत्र प्रतिपादितः। किं नाम एकाम्रक्षेत्रम् इत्युक्ते लिङ्गकोटिसमायुक्तं वाराणसी समं शुभम् एकाम्रकेति विख्यातं तीर्थाष्टकसमन्वितम्। इत्युक्ते यत्र कोटिसमायुक्तं लिङ्गम् इत्युक्ते यत्र बहुप्रकारकाणि लिङ्गानि बहूनि लिङ्गानि भवन्ति, यथा वाराणस्यां भवन्ति तद्वत् एकाम्रक्षेत्रे अनेकानि लिङ्गानि भवन्ति। तत्र तीर्थाष्टकसमन्वितम् अष्टतीर्थान्यपि तत्र वर्तन्ते। एकाम्रवृक्षस्तत्रासीत् पुराकल्पे द्विजोत्तमः। पुरा पूर्वकाले कदाचित् युगान्तरे तत्र एकः आम्रवृक्षः आसीत्। अतः नाम्ना तस्यैव तत् क्षेत्रम् एकाम्रकमिति श्रुतम्। अतः एकः एव तत्र आम्रवृक्षः आसीदिति कारणेन तन्नाम्ना एव तत् क्षेत्रं श्रुतं प्रसिद्धं जातम्। अतः एकाम्रक्षेत्रम् इति तस्य क्षेत्रस्य माहात्म्यम् अत्र 93 श्लोकैः क्रियते अस्मिन् 1चत्वारिंशे अध्याये। पुनश्च अग्रे 2चत्वारिंशे अध्याये वस्तुतः पूर्वमेव उक्तं बहवः अध्यायाः सन्ति। एकैकम् अध्यायं स्वीकुर्मश्चेदपि अवान्तरविषयाः अपि बहवः वर्तन्ते। तथापि उदाहरणमात्रेण केचन अध्यायाः केचन विषयाः एव स्वीकृताः। विशिष्य 2चत्वारिंशे अध्याये 49 श्लोकैः उत्कलक्षेत्रवर्णनं क्रियते। इदानीं ओडिस्सा इति यद् वयं वदामः तादृशक्षेत्रस्य वर्णनं तत्र क्रियते। आस्ते यत्र स्वयं देवः मुक्तिदः पुरुषोत्तमः धन्यास्ते विबुधः प्रख्याः ये वसन्ति उत्कले नराः। ये नराः उत्कले वसन्ति विबुध प्रसिद्धाः ते धन्याः। किमर्थम् इत्युक्ते यत्र स्वयं मुक्तिदः पुरुषोत्तमः जगन्नाथः स्वयं निवसति, अतः ते उत्कले विद्यमानाः नराः धन्याः इति। तीर्थराजजले स्नात्वा पश्यन्ति पुरुषोत्तमं स्वर्गे वसन्ति ते मर्त्या न ते यान्ति यमालये। अतः तत्र तीर्थराजजले स्नात्वा ये पुरुषोत्तमं पश्यन्ति ते मर्त्याः जनाः स्वर्गे निवसन्ति, पुनः यमालये ते न यान्ति इति उच्यते। अतः भगवतः पुरुषोत्तमस्य निवासस्थानमिति कृत्वा तस्य दर्शनानन्तरं पुनः यमालये तेषां जनानां गमनं न भवति। पुनश्च ये वसन्त्युत्कले क्षेत्रे पुण्ये श्रीपुरुषोत्तमे सफलं जीवितं तेषाम् उत्कलानां सुमेधसाम्। अतः बुद्धिमताम् उत्कलानां तत्र जीवनं सफलं। किमर्थमित्युक्ते ये उत्कले निवसन्ति
ते पुण्ये क्षेत्रे भगवतः श्रीपुरुषोत्तमस्य जगन्नाथस्य पुण्ये क्षेत्रे निवसन्ति इति कारणेन तेषां बुद्धिमताम् उत्कलानां जीवनं सफलम् इति एवं रूपेण तत्र उत्कलस्य माहात्म्यम् उत्कलक्षेत्रस्य प्रभावश्च विशिष्य भगवतः पुरुषोत्तमस्य कारणेन वर्णितः वर्तते, माहात्म्यं वर्णितं वर्तते 49 श्लोकैः। अग्रे अवन्तिका वर्णनं क्रियते। अवन्तिका इति मध्यप्रदेशे सम्प्रति प्रसिद्धा नगरी। अवन्ती नाम नगरी मालवे भुवि विश्रुता बभूव तस्य नृपतेः पृथिवी ककुदोपमा हृष्टपुष्टजनाकीर्णा दृढप्राकारतोरणा दृढयन् दृढयन्त्रार्गलद्वारा परिखाभिरलङ्कृता नानावणिक्समाकीर्णा नानाभाण्डसुविक्रिया। एवं रूपेण अग्रेपि वर्णनं क्रियते। तत्र अवन्ती नाम नगरी मालवे भुवि विश्रुता, मध्यप्रदेशस्य माल्वा इति सम्प्रति उच्यते। तादृशे प्रसिद्धायां भुवि विश्रुता नगरी भवति तत्र अवन्ती नाम नगरी। तादृशनगर्याः प्रसिद्धिः तत्र वर्ण्यते। यत्र हृष्टाः पुष्टाः जनाः निवसन्ति, पुनः दृढप्राकारतोरणा या नगरी भवति, दृढयन्त्रालगलद्वारा परिखाभिः अलङ्कृता या नगरी भवति, पुनश्च नानाव्यापारिसमाकीर्णा या नगरी भवति, नानाभाण्डसुविक्रिया या नगरी भवति, सा अवन्तिका प्रसिद्धा भवति इति अवन्तिकावर्णनं 24 अध्याये 89 श्लोकैः अवन्तिकावर्णनम् अत्र विहितं वर्तते। एवमेव अग्रे 44 अध्याये इन्द्रद्युम्नस्य दक्षिणोदधि तटगमनं वर्ण्यते। तत्रापि 89 श्लोकाः भवन्ति। पुनश्च पुरुषोत्तममाहात्म्यं पुरुषोत्तमक्षेत्रस्य वर्णनम् एतद् बहुधा अस्मिन् पुराणे आयाति। अतः उदाहरणमात्रम् अग्रिमाध्यायस्य केचन श्लोकाः स्वीकृताः। उत्तमः पुरुषो यस्मात् तस्मात् स पुरुषोत्तमः। पुरुषोत्तमः कः इत्युक्ते यस्मात् उत्तमः पुरुषः, तस्मात् येन कारणेन सः पुरुषः उत्तमः, तस्मात् सः पुरुषोत्तमः इति। दक्षिणस्योदधेस्तीरे न्यग्रो तत्पुरुषोत्तमक्षेत्रं कुत्र वर्तते इति। दक्षिणस्योदधेस्तीरे न्यग्रोधो यत्र तिष्ठति दशयोजनविस्तीर्णं क्षेत्रं परमदुर्लभम् इति। यत्र यस्मिन् उदधेः सागरस्य दक्षिणे तीरे न्यग्रोधवृक्षः अश्वत्थवृक्षः तिष्ठति, तादृशं क्षेत्रं भवति दशयोजनविस्तीर्णं परमदुर्लभं पुरुषोत्तमक्षेत्रम् इति। तत्र पुरुषोत्तमक्षेत्रस्य निर्देशः मुख्यतया अनेन श्लोकेन कृतः। एवमेव तत्र पुरुषोत्तममाहात्म्यं बहवः विषयाः अस्मिन् अध्याये वर्णिताः। 44 तत्र 30 श्लोकाः वर्तन्ते। एवमेव तत्र इतोपि बहवः विषयाः सन्ति। ते विषयाः मया परित्यक्ताः, यतोहि समयः अल्पः इति कारणेन। अग्रिमाध्यायेषु तत्र वाराणसी माहात्म्यं, पुनः इन्द्रद्युम्नविषये एव बहवः अध्यायाः सन्ति। तस्य प्रासादनिर्माणं, तस्य माहात्म्यम् इत्यादिकम् अग्रिमेषु अध्यायेषु वर्णितं वर्तते। पुनः मार्कण्डेयविषयेपि अग्रिमेषु अध्यायेषु वर्णितं।
मार्कण्डेयाख्यानम् इत्यारभ्य तत्र वर्णनं क्रियते। पुनः भगवतः श्रीकृष्णस्य जन्म आरभ्य तस्य गोवर्धनधारणादिविषयाः अग्रिमेषु अध्यायेषु निरूपिताः। पुनः नारसिंहमाहात्म्यं, श्वेतमाधवमाहात्म्यं, पुनः समुद्रस्नानविधिः, समुद्रस्नानमाहात्म्यम्, एवं तत्र द्वादशयात्रानिरूपणं, द्वादशयात्रामाहात्म्यं, बलिप्रशंसा, एवं तत्र बहवः विषयाः निरूपिताः सन्ति। एवं अन्ते धर्मविषये इत्युक्ते मोक्षविषयम् उक्त्वा, यतोहि धर्मः, अर्थः, कामः, मोक्षः इति पुरुषार्थचतुष्टयम् अस्माकं संस्कृतेः मुख्यः विषयः। अतः अन्ते तत्र पुराणपठनेन मोक्षः कथम् इति मोक्षविचारः अन्ते क्रियते। पुनः धर्माचरणविषये धर्मस्य प्रशंसा, धर्मस्य माहात्म्यम् अग्रे क्रियते। पुनः अन्ते तत्र पुराणप्रशंसा क्रियते। धर्मोऽत्र मातापितरौ नरस्य धर्मः सखा चात्र परे च लोके त्राता च धर्मस्त्विह मोक्षदश्च धर्मादृते नास्ति तु किञ्चिदेव इति तत्र धर्मस्य माहात्म्यं। पुनः इदं रहस्यं श्रेष्ठं च पुराणं वेदसंहितं न देयं दुष्टमतये नास्तिकाय विशेषतः। इदं श्रेष्ठं पुराणं वेदसंहितं दुष्टमतये नास्तिकाय विशेषतः न देयम् इति अन्ते पुराणस्य रहस्यं यथा सर्वत्र अन्ते कथ्यते नास्तिकाय न देयं, तद्वत् दुष्टमतये नास्तिकाय इदं पुराणमपि श्रेष्ठं न देयम् इति कथ्यते अन्तिमे अध्याये। तत्र धर्मस्य माहात्म्यकथनावसरे अन्ते भगवता व्यासेन कथ्यते, धर्मे मतिर्भवतु वः पुरुषोत्तमानां सह्येक एव परलोकगतस्य बन्धुः अर्थास्त्रियश्च निपुणैरपि सेव्यमानाः नैव प्रभावमुपयान्ति न च स्थिरत्वम् इति सर्वदा पुरुषोत्तमानां वः धर्मे मतिर्भवतु, धर्मे सर्वदा प्रवृत्तिः भवतु इति कथ्यते। धर्मेण राज्यं लभते मनुष्यः स्वर्गं च धर्मेण नरः प्रयाति आयुश्च कीर्तिं च तपश्च धर्मं धर्मेण मोक्षं लभते मनुष्यः इति धर्मस्य माहात्म्यकथनावसरे सर्वोऽपि मनुष्यः धर्मेण राज्यं लभते, धर्मेणैव मनुष्यः स्वर्गं प्रयाति, आयुः, कीर्तिं, तपः धर्मेण मोक्षं लभते मनुष्यः। अन्ततो गत्वा धर्मेणैव नरः मोक्षं प्राप्नोति इति। अग्रे पूर्वमेव उक्तमस्ति, धर्मेण धर्मोऽत्र मातापितरौ नरस्य इत्युक्ते मनुष्यस्य मातापितरौ कौ इत्युक्ते धर्मः। धर्म सखा कः धर्मः, मनुष्यस्य परे परे च इहलोके च सखा कः इत्युक्ते धर्मः। मोक्षदः कः धर्मः, अस्माकं रक्षकः कः धर्मः। अतः धर्मादृते किञ्चिदपि नास्ति इति धर्मस्य माहात्म्यम् अग्रे कथ्यते। एवमेव इदं मयोक्तं प्रवरं पुराणं पापापहं धर्मविवर्धनं च श्रुतं भवद्भिः परमं रहस्यम् आज्ञापयध्वं मुनयो व्रजामि इति तत्र अन्ते इदं श्रेष्ठं व्यासेन यत् पुराणं कथितं तत् पापापहं,
पापम् अपहन्ति धर्मविवर्धनं करोति। अतः एतत् परमं रहस्यं पुराणं भवद्भिः श्रुतम्। अनन्तरं तत्र रोमहर्षणः यः सूतः मुनीन् नैमिषारण्ये ब्रह्मपुराणं कथयन् आसीत्, सः कथयति आज्ञापयध्वं मुनयो व्रजामि इति अन्ते अन्तिमं वाक्यम् एतद्भवति। अहं व्रजामि मुनयः, हे मुनयः यूयम् आज्ञापयध्वम् इति। तत्र अयं श्लोकः अन्ते वर्तते। तोपि आहत्य 245 अध्यायाः सन्ति इति क्वचित् लिखितमस्ति। 246 अध्यायाः वर्तन्ते इत्यपि क्वचित्। अतः अत्र यत् पुस्तकं प्राप्तं तत् प्रामाण्येन आहत्य 246 षट्चत्वारिंशदधिकद्विशतम् अध्यायाः ब्रह्मपुराणे भवन्ति इति। तत्र अन्तिमे अध्याये तत्र रोमहर्षणः अस्य पुराणस्य पठनेन, अस्य पुराणस्य श्रवणेन किं फलं प्राप्यते इति तत्र कथयति। एवं पुरा मुनीन् व्यासः पुराणं लक्षणया गिरा दशाष्टदोषरहितैः वाक्यैः सारतरैर्द्विजाः पूर्णमस्तमलैः शुद्धैः नानाशास्त्रसमुच्चयैः जातिशुद्धसमायुक्तं साधुशब्दोपशोभितम् पूर्वपक्षोक्तिसिद्धान्तपरिनिष्ठासमन्वितं श्रावयित्वा यथा न्यायं विरराम महामतिः। तेऽपि श्रुत्वा मुनिश्रेष्ठाः पुराणं वेदसंहितम् आद्यं ब्रह्माभिधानं च सर्ववाञ्छाफलप्रदम् इति। तत्र आद्यं पुराणं ब्रह्माभिधानं भवति, एतत् सर्ववाञ्छाफलप्रदम् इति हृष्टा बभूवुः सुप्रीताः विस्मिताश्च पुनः पुनः प्रशशंसुः तदा व्यासं कृष्णद्वैपायनं मुनिम् इति। सर्ववाञ्छाफलप्रदस्य अस्य ब्राह्मपुराणस्य श्रवणेन सर्वेपि तत्र सन्तुष्टाः, अनेन व्यासमपि प्रशशंसुः इति तत्र रोमहर्षणः मुनीन् प्रति कथयति। पुनः मुनयः पृच्छन्ति, अहो त्वया मुनिश्रेष्ठ पुराणं श्रुतिसम्मितं सर्वाभिप्रेतफलदं सर्वपापहरं परं प्रोक्तं श्रुतं तथास्माभिः विचित्रपदमक्षरं न तेऽस्त्यविदितं किञ्चित् त्रिषु लोकेषु वै प्रभो। इत्युक्ते एतस्य ब्राह्मपुराणस्य श्रवणेन त्रिषु लोकेषु अविदितं किञ्चित् तव नास्ति। इत्युक्ते भवान् त्रिषु लोकेषु विद्यमानं सर्वमपि अत्र कथितवान् वर्तते। अतः हे प्रभो न तेऽस्त्यविदितं किञ्चित् त्रिषु लोकेषु विद्यते इति मुनयः कथयन्ति। सर्वज्ञस्त्वं महाभाग देवेष्विव बृहस्पतिः नमस्यामो महाप्राज्ञं ब्रह्मिष्ठं त्वां महामुनिम् इति तत्र रोमहर्षणस्य प्रशंसां तत्र मुनयः कुर्वन्ति। ये त्वया तु वेदार्थाः भारते प्रकटीकृताः कश्शक्नोति गुणान् वक्तुं तव सर्वान् महामुने इति। हे महामुने, तव सर्वान् गुणान् वक्तुं कः शक्नोति? यतोहि त्वया तु भारते प्रकटीकृताः वेदार्थाः उक्ताः, प्रकटीकृताः नाम पुराणद्वारा सर्वेपि वेदार्थाः त्वया प्रकटीकृताः। अतः हे महामुने, तव सर्वान् गुणान् वक्तुं कः शक्नोति इति। अधीत्य चतुरो वेदान् साङ्गान् व्याकरणानि च कृतवान् भारतं शास्त्रं तस्मै ज्ञानात्मने नमः इति। चतुरः नाम वेदव्यासस्य प्रशंसा क्रियते।
चतुरः वेदान् पुनः साङ्गान् वेदान् एवं व्याकरणानि च अधीत्य यः व्यासः भारतं शास्त्रं कृतवान् तस्मै ज्ञानात्मने नमः। नमोऽस्तु ते व्यास विशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयप्रदीपः इति प्रसिद्धः एव श्लोकः। अयम् अस्मिन् पुराणे एकादशः श्लोकः अन्तिमे अध्याये वर्तते। एवमेव अज्ञानतिमिरान्धानां भ्रामितानां कुदृष्टिभिः ज्ञानाञ्जनशलाकेन त्वया चोन्मीलितादृशः इति तत्र अज्ञानतिमिरान्धानां भ्रामितानां कुदृष्टिभिः भवता ज्ञानाञ्जनशलाकेन दृशः इत्युक्ते नेत्राणि उन्मीलितानि सन्ति। एवम् उक्त्वा समभ्यर्च्य व्यासं ते चैव पूजिताः जग्मुर्यथागतं सर्वे कृतकृत्याः सुमाश्रमम् इति तत्र रोमहर्षणात् एतत् पुराणं श्रुत्वा इत्युक्ते व्यासस्य पूजां विधाय सर्वेपि कृतकृत्याः सन्तः मुनयः यथागतं एतत् श्रुत्वा स्वमाश्रमं जग्मुः। तथा मया मुनिश्रेष्ठा कथितं हि सनातनं पुराणं सुमहापुण्यं सर्वपापप्रणाशनम्। अतः इत्युक्ते रोमहर्षणेन यत् सनातनं पुराणं कथितं तत् सुमहापुण्यं वर्तते, सर्वपापप्रणाशकं वर्तते। यथा भवद्भिः पृष्टोऽहं सम्प्रश्नं द्विजसत्तमाः व्यासप्रसादात् तत्सर्वं मया सम्परिकीर्तितम् इति रोमहर्षणः कथयति। यत्किमपि मया अत्र परिकीर्तितं नाम ब्राह्मे पुराणे तत्सर्वमपि व्यासप्रसादात् तत्सर्वम् इति कथयति। सर्वमपि व्यासानुग्रहादेव एतत् सर्वमपि संकीर्तितं वर्तते, सम्परिकीर्तितं वर्तते। अतः इदं गृहस्थैः श्रोतव्यं यतिभिर्ब्रह्मचारिभिः धनसौख्यप्रदं नृणां पवित्रं पापनाशनम्। इदं गृहस्थैः श्रोतव्यं यतिभिः ब्रह्मचारिभिः इत्युक्ते यत्किमपि इदानीं परिकीर्तितं पुराणं तत्सर्वं गृहस्थैः यतिभिः ब्रह्मचारिभिः अवश्यं श्रोतव्यं। धनसौख्यप्रदं नृणां पवित्रं पापनाशनम्। यतोहि अस्य श्रवणेन जनानां धनसौख्यप्रदं भवति, धनसौख्यानि लभ्यन्ते, एवं पवित्रं पुनः पापनाशनं च भवति इति। तथा ब्रह्मपरैः विप्रैः ब्राह्मणाद्यैः सुसंयतैः श्रोतव्यं सुप्रयत्नेन सम्यक् श्रेयोभिकाङ्क्षिभिः। अतः प्रयत्नेन ये श्रेयः अभिकाङ्क्षन्ति तादृशैः ब्राह्मणाद्यैः नियन्त्रितैः सुसंयतैः संयमयुक्तैः ब्रह्मपरकैः जनैः अवश्यमेतत् पुराणं प्रयत्नेन श्रोतव्यम्। प्राप्नोति ब्राह्मणो विद्यां क्षत्रियो विजयं रणे वैश्यस्तु धनमक्षय्यं शूद्रः सुखमवाप्नुयात्। अस्य पुराणस्य श्रवणेन पठनेन ब्राह्मणः विद्यां प्राप्नोति, क्षत्रियः रणे विजयं प्राप्नोति, पुनः वैश्यः अक्षय्यं धनं प्राप्नोति, शूद्रस्तु सुखं प्राप्नोति इति अस्य पुराणस्य फलमपि कथितं। यं यं काममभिध्यायन् शृणोति पुरुषः शुचिः तं तं काममवाप्नोति नरो नास्त्यत्र संशयः इति। यः शुद्धः पवित्रः पुरुषः यं यं कामम् अभिध्यायति अभिध्यायन् शृणोति तं सर्वमपि अभीष्टं सः निस्संशयेन प्राप्नोति पुराणश्रवणेन। पुराणं वैष्णवं त्वेतत् सर्वकिल्बिषनाशनं विशिष्टं सर्वशास्त्रेभ्यः पुरुषार्थोपपादकम्। धर्मकामार्थ मोक्ष पुरुषार्थ प्रतिपादकम् इदं पुराणं विनाशकं भवति। अतः सर्वशास्त्रेभ्यः इदं पुराणं विशिष्टं वर्तते। अतः एतत् पुराणम् अवश्यं श्रोतव्यं, पठनीयमिति।
एतद्वो यन्मयाख्यातं पुराणं वेदसंहितं श्रुतेऽस्मिन् सर्वदोषोत्थः पापराशिः प्रणश्यति इति पुराणस्य माहात्म्यमपि अस्मिन् पुराणे कथितं। मया यत्किमपि वेदसंहितं पुराणमत्र कथितमस्ति, अस्मिन् श्रुते सर्वदोषोत्थः पापराशिः प्रणश्यति, सर्वदोषोद्भवः पापसमूहः नष्टो भवति इति। प्रयागे पुष्करे चैव कुरुक्षेत्रे तथार्बुदे उपोष्य यदवाप्नोति तदस्य श्रवणान्नरः। नाम प्रयागे पुष्करे कुरुक्षेत्रे यत्किमपि उपोष्य आप्नोति तत् अस्य पुराणस्य श्रवणेन नरः प्राप्नोति इति। तादृशं फलम् अस्य पुराणस्य श्रवणेन पठनेन प्राप्नोति इति पुराणस्य माहात्म्यं कथितं। यदग्निहोत्रे सुहुते वर्षेणाप्नोति वै फलं महापुण्यमयं विप्राः तदस्य श्रवणात् सकृत्। अस्य पुराणस्य सकृत् श्रवणेन विप्राः महापुण्यमयं फलं प्राप्नुवन्ति। यद् अग्निहोत्रे सुहुते अपि वर्षैः न प्राप्यते, तादृशं महत् फलम् अस्य पुराणस्य श्रवणेन सकृदेव श्रवणेन जनाः विप्राः प्राप्नुवन्ति इति। एवं रूपेण तत्र इतोपि विशदतया पुराणस्य फलम् अग्रेपि वर्णितमस्ति। यज्ञेष्ठशुक्लद्वादश्यां स्नात्वा वै यमुना जले मथुरायां हरिं दृष्ट्वा प्राप्नोति पुरुषः फलम्। ज्येष्ठशुक्लद्वादश्यां यमुनानद्यां स्नात्वा मथुरायां हरिं पश्यति चेत्, भगवन्तं हरिं पश्यति चेत् तत्र पुरुषः मानवः फलं प्राप्नोति। तदाप्नोति फलं सम्यक् समाधानेन कीर्तनात्। तादृशं फलं समाधानेन अवधानेन पुराणस्य कीर्तनात् तादृशं फलं प्राप्नोति इति। अस्य हितो विप्राः केशवार्पितमानसः इति। यत्फलं क्रियमालोक्य पुरुषोऽथ लभेन्नरः तत्फलं समवाप्नोति यः पठेत् शृणुयादपि इति। अग्रेपि इदं यः श्रद्धया नित्यं पुराणं वेदसंहितं यः पठेत् शृणुयान्मर्त्यः स याति भुवनं हरेः इति। एवमेव अग्रे तत्र पुराणस्य माहात्म्यं, पुराणस्य फलं प्रतिपादितं वर्तते अन्तिमे अध्याये। एवञ्च अस्मिन् ब्राह्मणे पुराणे मङ्गलश्लोकादारभ्य पुराणप्रशंसापर्यन्तं सहस्राधिकाः विषयाः तत्र प्रतिपादिताः। विशिष्य तत्र यथा पूर्वं कथितम्, इयं भारतभूमिः कर्मभूमिः वर्तते, ज्ञानभूमिः वर्तते, आध्यात्मिकभूमिः वर्तते। अतः तदाधारेण अत्र भिन्न राजानां चरित्रं, पुनः भगवतां तत्र अस्यां कर्मभूमौ उपस्थितिः। यतोहि इयं भगवद्भूमिः इति उच्यते। देवाः अपि एतस्यां भूमौ निवासं कर्तुम् इच्छन्ति। अत एव तत्र कदाचित् पापमपि आचरन्ति, येन क्षीणे पुण्ये मर्त्यलोकं विशन्ति इति वाक्यं वर्तते। अतः भूलोकस्य इत्युक्ते भारतभूमेः तत्र माहात्म्यमपि तत्र तत्र विविधैः अध्यायैः, विविधैः श्लोकैः भारतभूमेः माहात्म्यमपि तत्र कथितं वर्तते। पुनः तत्र तत्र भिन्नभिन्नशास्त्राणां विषयेपि विचारः आगतः। यथा तत्र योगविषये, साङ्ख्यविषये तत्र विचाराः प्रस्तुताः। एवम् अस्मिन् पुराणे विविधाः विषयाः अन्तर्गताः सन्ति, वर्णिताः वर्तन्ते। तत्र गृहस्थजीवनादिविषयेपि विचाराः वर्णिताः। पुनः श्राद्धादिविचाराः वर्णिताः, वर्णाश्रमादिव्यवस्था विचाराः वर्णिताः सन्ति। एवं साकल्येन सृष्टिमारभ्य
अवान्तर उपाख्यानैः कथाभिः नैके जीवनसम्बद्धाः विषयाः अस्मिन् पुराणे वर्णिताः वर्तन्ते। महोदय, आम्, धन्यवादः। वस्तुतः किं वक्तव्यं किं न वक्तव्यम् इति चिन्तने एव वस्तुतः अत्र महान् भ्रमः भवति। यतोहि एकं विषयं स्वीकुर्मः, अपरं विषयं त्यजामश्चेत् तर्हि तत्र किं पुण्यं किं पापं। यतोहि अत्यन्तं जीवनसम्बद्धाः नैके विषयाः अस्मिन् पुराणे वर्तन्ते। कः मुख्यः विषयः कः अमुख्यः विषयः इत्येव तत्र निर्णेतुं न शक्यते। तादृशाः नैके विषयाः सन्ति। वस्तुतः 18 पुराणानि, तत्र एकं पुराणं, तत्रापि केचन विषयाः। एतादृशं वक्तुमेव महान् समयः अपेक्षते। महदध्ययनमपि अत्र अनुसन्धानमपि कर्तुं इत्युक्ते नैके विषयाः सन्ति। वस्तुतः भारतभूमेः परिचयः यदि भवेत् तर्हि अवश्यम् एतादृशानां पुराणानाम् अध्ययनम् अवश्यं करणीयं, येन अस्माकं भूमेः परिचयः, भारतभूमेः, कर्मभूमेः, ज्ञानभूमेः परिचयो भवति। तत्र व्यासभगवता इत्युक्ते तत्र नैमिषारण्ये काचित् कल्पना कृता। यथा एकः अस्माकं परम्परायामस्ति, ज्येष्ठः बालानां कृते कथां कथयति, तद्वत् नैमिषारण्येपि मुनीनां कृते तत्र रोमहर्षणः सर्वविधं वृत्तान्तं कथयति। तत्र इत्युक्ते युगयुगान्तरे विद्यमानान् विषयान् स्वीकृत्य इति काचित् तत्र कल्पना कृता अस्ति। इत्युक्ते यथा गुरुशिष्य परम्परायाम् अध्ययनं श्रवणं भवति, तद्वत् अत्रापि अन्येषु पुराणेषु यथा सम्प्रदायः, तथैव ब्रह्मपुराणेपि कश्चन सम्प्रदायः तत्र आदितः वर्णितः। इत्युक्ते रोमहर्षणः इति कश्चित् मतिमान् सूतः मुनीनां कृते नैमिषारण्ये एतं पुराणं श्रावितवान् इति। यद्यपि अत्र विद्यमानाः विषयाः भगवता व्यासेन रचिताः, उक्ताः, तथापि पुराकाले एवं श्राविताः इति कश्चन सन्दर्भः अत्र वर्णितो वर्तते। एवम् एतावत् उक्त्वा अहं विरमामि। वस्तुतः इतोपि विषयाः वक्तव्याः, मुख्याः विषयाः अपि सन्ति। तथापि तत्र कियत् उच्यते चेत् लाभकरं, किं न उच्यते चेत् समीचीनम् इति कश्चन तत्र विभ्रमः अपि जायते। यतोहि कालोचितमपि आलोचनीयं भवति। तदाधारेण अत्यल्पाः विषयाः एव मया उक्ताः। वस्तुतः अत्र श्लोकाः एव सन्ति। पुनः प्रायः 95% श्लोकाः सरलाः सन्ति। अतः अनुष्टुप् श्लोकैः, अनुष्टुप् छन्दसि अत्र श्लोकाः वर्तन्ते। अतः प्रायः सर्वैरपि संस्कृतज्ञैः इदं पुराणं पठनीयम्, इत्युक्ते पठितुं योग्यं वर्तते। अतः अत्र कठिनाः श्लोकाः इति न भासन्ते। परन्तु पूर्वापरविचारः अत्र अवगमने क्लेशकरः भवितुमर्हति। कुतः आरम्भः, कुतः समाप्तिः, किं प्रकरणं, किं सम्बद्धं वर्तते, एतादृशविचाराः तत्र अवश्यं योजनीयाः, सम्बन्धनीयाः भवन्ति। तेन पौर्वापर्यदोष निवारणमपि भवितुमर्हति। अतः किञ्चित् यथामति अत्र मया प्रस्तुतम्। अतः अवसरं प्रदत्तवद्भ्यः आयोजकेभ्यः मम हार्दाः धन्यवादाः। एतावदुक्त्वा विरमामि विस्तरात्। ते केऽपि महोदयस्य सकाशात् ज्ञातुमिच्छन्ति चेत् प्रष्टुमर्हन्ति।
చాలా బాగుంది గురుగారు, అద్భుతంగా మీరు చెప్పారు, మాకు చాలా సంతోషం అనిపించింది. धन्यवादः महोदय। वस्तुतः मयापि ज्ञातव्यं बहु वर्तते। यतोहि पुराणम् इति पुरा नवं पुराणं, पुरापि नवं। यद्यपि पुराणम् इति पुरा भवं प्राचीनं, तथापि प्रत्येकं श्लोकं पठामश्चेत् तत्र नवीनाः विषयाः भासन्ते, नवीनाः विषयाः ज्ञायन्ते, अस्माकं संस्कृतेः परिचयो भवति। अतः विशिष्य చాలా मया చాలా धन्यवादः। ఆర్గనైజ్డ్ గా చాలా విపులంగా చెప్పారండి. ధన్యవాదాలండి. చాలా బాగా తెలిసింది మాకు. ధన్యవాదాలు. చాలా బాగా చెప్పారు. మీరందరూ సీనియర్ ఇక్కడ కూర్చొని ఆశీర్వాదం చేశారు, అందుకోసం మా తరపు ధన్యవాదాలు. నమస్కారం అండి. నమస్కారం సార్, ఇవాళ మహద్భాగ్యము. ఎందుకంటే విధాత